महेश्वराय च महेश्वराय च शिवाय च शिवतराय च वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमदनाय नमः सर्वभूतदमनाय नमः अघोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते अश्वरुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि रुद्र प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मा शिवा मे अस्तु सदा शिवं हरिः ओं नमो भगवते रुद्राय अग्निदेवाभ्यो नमः असुरक्षवाजिनो